उद्यत भानु सहस्र कांति वरुणा क्षौमां शिरो मालिका रक्तालिप्त पयोधरां जपवटिं विद्यामभीतिं वरम् हस्ताब्जैर्दधतिं त्रिनेत्र विलसद् वक्त्रारविर्दश्रियं देवीं बद्धहिमांशुरत्नमुकुटां वंदे रविन्दस्थितां। अथ तृतयोऽध्यायः। ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानी चिक्षुरः कोपा व्ययो योद्धुमथाम्बिकाम् स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरेः शृङ्गम् तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जगान तुरगान बाणैर् यन्तारं चैव वाजिना चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्न धन्वानमाशुगैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवी खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यतिवेगवान् तस्यः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः चिक्षेप च ततत् सत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बमिवाम्बरात् दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तेन तच्छतधानीतम् शूलं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगाम गजारूढ श्चामरस्त्री दशार्दना सोऽपि शक्तिं ममूचाथ देव्यास्थामम्बिकाद्वतम् हूंकाराभिहतां भूमौ पातयामास निष्प्रभाम् भग्नां शक्ति निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि साच्छिनत् ततः सिंह समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधे
तेनोच्चैस्त्री दशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान् महिं गतौ युधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिर चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टीतलश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातै चूर्णयामास चोद्धतम् बाष्क्रलम् भिन्दिपालेन बाणैस्ताम्रम् तथान्धकम् उग्रास्यमुग्रिवीर्यम् च तथैव च महाहनु त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी विडालस्यासिनाकायात् पातयामास वैशिरः दुर्धरम् दुर्मुखम् चोभौ शरैर्निन्येयमक्षयम् एवम् संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् काश्चित्तुण्डप्रहारेण पुरक्षेपैस्तथा परान् लाङ्गुलताडिताश्चान्यान् शृङ्गाभ्याम् च विदारितान् वेगेन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीक मव्यधावत सोऽसुरः सिंहं हन्तु महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्य खुरक्षुन्न महीतलः शृङ्गाभ्याम् पर्वतानुच्चाम् चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत लाङ्गुलेनाहतश्चाब्दिः प्लावयामास सर्वतः दूतशृङ्गविभिन्नाश्च खण्डम् खण्डम् ययुर्धनः श्वासानिलास्ता शतशो निपेतुर्नभसोचला इति क्रोधासमात्मात् मापतन्तम् महासुरम् दृष्ट्वा सा चण्डिका कोपम् तद्वधाय तदाकरोत् साक्षिप्त्वा तस्य वै पाशम् तम् बबन्ध महासुरम् तत्याज माहिषम् रूपम् सोऽपि बद्धो महामृधे ततः सिंहो भवत् सद्यो यावतस्याम्बिका शिरः छिन्नत्ति तावत् पुरुषः खड्गपाणिरदश्यत तत एवाशु पुरुषम्
देवी चिच्छेदसायकै तं खड्गचर्मणा साधन् ततः सोमोन्महागजः करेण च महासिंहं तं चकर्ष जगर्ज च कर्षतस्तोकरं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम् तत क्रुद्धा जगन्माता चंडिका पानमुत्तमम् पपौ पुनः पुनश्चैव जहासारुण लोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरां सा च तां प्रहितांस्तेन चूर्णयन्ती शरोत्करै उवाच तं मदोद्धूत मुखरागाकुलाक्षरम् ॐ देव्युवाच गर्ज गर्ज क्षणम् मूढ मधुयावत् पिबाम्यहम् मया त्वयि हते त्रैव गर्जिष्यन्त्याशु देवता ऋषिर्वाच एवमुक्त्वा समुत्पत्य सारुढातं महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्त स्तया निजमुखात्तत अर्धनिक्रान्त एवासीत् देव्यावेण्येण संवृत अर्धनिक्रान्त एवासौ युद्धमानो महासुरः तया महासिना देव्या शिरच्छित्त्वा निपातितः ततो हाहा कृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्ष च परं जग्मु सकला देवतागणा तुष्टवोस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नन्द्रुतुश्चाप्सरोगणा श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सत्या संतो जगदंबार्पणमस्तु।